आबाल वृद्ध वनिता सर्वेंग पशुवृत्तयः निर्जग्मुर्गोकुलादीना कृष्ण दर्शन लालसा स्मृत्वा चराचर गुरुं पुरुषं पुराणं नारायणं तमर्णं मनसा जगाम न्यायो हि दण्डः कृतकिल्बिषेऽस्मिन् तवावतार खलनिग्रहाय रिपोसुतानामपि तुल्यदृष्टे धत्तेदमम् फलमेवानुशंसन् न नाकपृष्ठं न च सार्वभौमम् न पारमेष्ट्यं न रसाधिपत्यं न योगसिद्धि रपुनर्भवं वा वाञ्छन्ति यत् पादरजः प्रपन्ना भवान् हि कारणं तत्र सर्वज्ञो जगदीश्वर अनुग्रहं निग्रहं वा मन्यसे तद्विधेहिनः पर्जन्यो भगवान् इन्द्रो मेघास्तस्यात्मभूतयः ते विवर्षन्ति भूतानां प्रीणनं जीवनं पयः पर्जन्यो भगवान् इन्द्रो मेघास्तस्यात्मभूतयः ते विवर्षन्ति भूतानां प्रीणनं जीवनं पयः कर्मणा जायते जन्तुः कर्मणैव विलीयते सुखं दुःखं भयं क्षेमं कर्मणैवाभिपद्यते तस्मात् मच्छरणं गोष्ठं मन्नाथं मत्परिग्रहं गोपाये स्वात्मयोगेन सोऽयं मे व्रत आहितः इत्युक्तेकेन हस्तेन कृत्वा गोवर्धनाचलम् दधार लीलया कृष्ण छत्राकमिव बालकः क्व सप्ताहायनो बालः क्व महाद्विविधारणम् ततो नो जायते शंका ब्रजनाथ तवात्मजे भगवानपि तं शैलं स्वस्थाने पूर्ववत् प्रभु पश्यतां सर्वभूतानां स्थापयामास लीलया विशुद्धसत्त्वं तव धाम शान्तम् तपोमयं ध्वस्तरजस्तमस्कम् मायामयोऽयं गुणसम्प्रवाहो न विद्यते ते ग्रहणानुबन्धः एकादश्यां निराहार समभ्यर्च्य जनार्दनम् स्नातुं नन्दस्तु कालिन्द्या द्वादश्यां जलमाविशत् अद्य मे निवृतो देहो अद्यैवार्थो घृतः प्रभो त्वत्पादभाजो भगवन् न वापो पारमाध्वनः अजानता मामकेन मूढेन कार्यवेदिना आनीतोऽयं
तव पिता तद्भवाञ्छन्तुमर्हति आनीतोऽयं तव पिता तद्भवाञ्छन्तुमर्हति ते तु ब्रह्महृदं नीता मग्नाः कृष्णेन चोद्धृताः दद्रुशुर्ब्रह्मणो लोकम् यत्राक्रूरोऽध्यगात् पुरा यत्राक्रूरोऽध्यगात् पुरा नन्दादयस्तु तं दृष्ट्वा परमानन्दनिर्वृताः कृष्णं च तत्र छन्दोभिः स्तूयमानं सुविस्मिता कृष्णं च तत्र छन्दोभिः स्तूयमानं सुविस्मिता भगवान् पिता रात्रि शरदोत्फुल्लमल्लिकाः वीक्षरन्तुं मनश्चक्रे योगमायामुपाश्रितः योगमायामुपाश्रितः निशम्य गीतं तदनङ्गबरधरम् ब्रजस्त्रिय कृष्णगृहीतमानसा आजग्मुरन्योन्यमलक्ष्यतोद्यमा स यत्र कान्तो जवलोलकुन्दला नूतन जलधर रुचये गोपवधूटी दुकूल चौराय तस्मै कृष्णाय नमः संसारमहीरोहस्य वीर्याय लिम्पन्त्यः प्रमजन्त्योऽन्या अञ्जन्त्य काश्चलोचने व्यस्त्रस्तवस्त्राभरणा काश्चित् कृष्णान्तिकं ययुः स्वागतं वो महाभागा प्रियं किङ्करिवाणि वः ब्रजस्यानामयं कश्चित् ब्रूतागमनकारणम् श्रवणात् दर्शनात् ध्यानात् मयि भावोऽनुकीर्तनात् न तथा सन्निकर्षेण प्रतयात ततो गृहात् प्रतयात ततो गृहात् मैवं विभोर्हति भवान् गदितुं न संसम् सन्त्यज्य सर्वविषयान् तव पादमूलम् भक्ता भजस्व दुर्वग्रहमात्यजात्मा देवो यथादिपुरुषो भजते मुमुक्षु भजते मुमुक्षु भक्ता भजस्व दुर्वग्रहमात्यजात्मा देवो यथादिपुरुषो भजते मुमुक्षु चित्तं सुखेन भवता पहृतं गृहेषु यन्निर्विशत्य तु करावपि गृह्य कृत्ये पादौ पदं न चलतस्तव पादमूलात् यामः कथं व्रजमथो करवाम किं वा सिञ्चाङ्गनस्त्वदधरामृतपूरकेण हासावलोककलगीतजहच्छयाग्नि नो चेद्वयं विरहजान्युपयुक्तदेहा ध्यानेन याम पदयो पदवीं सखेते बाहुप्रसार परिरम्भ करालकोरु नीविस्तनालभन नर्मनखाग्रपातैः श्वेल्यावलोकहसतिर्ब्रजसुन्दरीणाम् उत्तम भयं रतिपतिं रमयांचकार किं ते कृतं चित्तपोवत केशवाङ्घ्रि
स्पर्शोत्सवोत्पुलकिताङ्गरुहैर्विभासि अप्यङ्घ्रिसम्भव उरुक्रम विक्रमादवा आहो वराह वपुषः परिरम्भणेन हो जाता है। यत्ते सुजात चरणाम बुरुहं स्तनेषु भीतास्तनैः प्रियदधि महिकर्कसेषु तेनाटवीमटसि तद्व्यततेन किंचित् कूर्पादिभिर्भ्रमतिभिर्भवदायुषामनः पादन्यासै विजुवितद्विसस्मृति भ्रूविलासै भज्जन मध्ये चलकुजपटिर्कुण्डलैर्गण्डलोलैः सुजन मुख्यः कवररसना ग्रन्थयः कृष्णबद्धो गायन्तस्तं तडितैवता मेघचक्रे विरेजुः विक्रीडितं व्रजवधोभिरिदं च विष्णोः श्रद्धान्वितो शृणुयात् अथ वर्णयेद्यः भक्तिं परां भगवति प्रतिलभ्य कामम् हरदरोगमास्वपहनोत्यचिरेण धीरः अहं विद्याधरः कश्चित् सुदर्शन इति श्रुतः श्रिया स्वरूप संपत्त्या विमानेनाचरं दिशः शापो मे नुग्रहायैव कृतस्तै करुणात्मभिः यदहं लोकगुरुणा पदास्पृष्टो हताशुभः वाम बाहु कृत वाम कपोलो बलगुत भ्रूरधरार्पित वैणु कोमलाङ्गुलिभिराश्रित मार्गं गोप्य ईरयति यत्र मुकुन्दः व्योमयान बनिता सह सिद्धै विस्मृता सदुपधार्य कलज्जा काम मार्गण समर्पित चित्ता कस्मलं ययोरपस्मृत निभ्यः हंस चित्रमवला शृणुतेदं हारहास पुरसे शिरवेद्य नन्दधूनरयमार्त जनानां नर्मदो यर्हि पूजित वेणो वृंदसो ब्रज ब्रशा मृग गावो वेणुवाद्य हृत चेतस आरा दंत दष्ट कवला धृत कर्णा नित्य तालिकित चेत्र निवासन बोल बंसी वारे की मनोरथान करोत्युच्चैः जनो दैव हतानपि युज्यते हर्ष शोकाभ्याम् तथाप्याज्ञां करोमि ते मनोरथान् करोत्युच्चैः जनो दैव हतानपि युज्यते हर्ष शोकाभ्याम् तथाप्याज्ञां करोमि ते किं मया चरितं भद्रं किं तप्तं परमं तपः किं बाधाप्यर्हते दत्तम् यद्रक्ष्याम्यद्य केशवम् द्रक्ष्यामि नूनं सुकपोलनासिकम् स्मितावलोकारुणकञ्जलोचनम् मुखं मुकुन्दस्य गुडालकाव्रतम् प्रदक्षिणं मे प्रचरन्ति वै मृगाः ददर्श कृष्णं रामं च ब्रजे गोदोहनं गतौ पीतनीलाम्बरधरौ वरदं पुरुहेक्षणौ अहो विधातस्तव न क्वचिद्दया
संयोज्य मैत्र्या प्रणयेन देहिनः ताश्चाकृतार्थान् व्यूनं च पार्थकम् विक्रीडितं तेर्भकचेष्टितं यथा नतोऽस्म्यहं त्वाखिलहेतुहेतुम् नारायणं पुरुषमाद्यमव्ययम् यन्नाभिजातादरविन्दकोशात् ब्रह्मा विरासी यत एष लोकः दास्यास्म्यहं सुन्दरकंससम्मता त्रिवक्त्रनामायनुलेपकर्मणि मदभावितं भोजपतेरतिप्रियम् विना युवां कोऽन्यतमस्तदर्हति मल्लानामसनिर्णृणां नरवरः स्त्रीणां स्मरो मूर्तिमान् गोपानां स्वजनो सतां क्षितिभुजाम् तास्ता स्वपित्रो शिशुः मृत्युर्भोजपते विराड विदुषाम् तत्त्वं परं योगिनाम् वृष्णीनां परदेवतेति विदितो रंगं गतस्ताग्रज मातरं पितरं वृद्धं भार्यां साध्वीं सुतं शिशुं गुरुविप्रं प्रपन्नं च कल्पो बिभ्रत्स्वसंमृतः तत्र प्रवयसोऽप्यासन् युवानोति बलौजस पिबन्तोक्षैर्मुकुन्दस्य मुखाम्बुजसुधाम्बुः गर्गात् यदकुलाचार्यात् गायत्रं व्रतमास्थितौ माता शत्रु पिता दैरी ये न बालो न पाठितः न शोभते सभा मध्ये हंस मध्ये बको यथा गच्छोद्धव व्रजं सौम्य पित्रोर्नौ प्रीतिमावह गोपीनां मद्वियोगाधीन् मत्सन्देशै विमोचय धारयन्त्यतिकृच्छ्रेण प्रायः प्राणान् कथञ्चन प्रत्यागमनसन्देशै वल्लभ्यो मे मदात्मिकाः नन्दः प्रीतः परिष्वज्य वासुदेव धियार्चयत् वासुदेव धियार्चयत् अपि स्मरति नः कृष्णः मातरं सुहृदः सखी गोपान् व्रजं चात्मनाथं गावो वृन्दावनं गिरिं यशोदा वर्ण्यमानानि पुत्रस्य चरितानि च प्रणत्यश्रूष्य वास्त्राक्षे स्नेहश्नुतपयोधरा युवां श्लाघ्यतमं नूनं देहिनामिह मानद नारायणेऽखिलगुरौ यत्कृतामतिरीदृशी न माता न पिता तस्य न भार्या न सत्सुतादयः नात्मीयो न परश्चापि न देहो जन्म एव च न देहो जन्म एव च दृष्टं श्रुतं भूतभवद्भविष्यत् तास्नुश्चरिष्णुर्महदल्पकं च विनाच्युताद्वस्तुतरां न वाच्यम्
स एव सर्वं परमार्थभूतः। अक्रूरः आगतः किं वा यः कंसस्यार्थसाधकः येन नीतो मधुपुरीं कृष्णः कमललोचनः किं साधयिष्यत् अस्माभिर्भरतो प्रेतस्य निष्कृतिम्। जानीमस्त्वां यदुपते पार्षदं समुपागतम् भर्त्रेह प्रेषतः पित्रोर्भवान् प्रिय चिकीर्षया। मधुपकितव बन्धो मास्पृशाङ्घ्रीं सपत्न्या कुचविलुलितमाला कुङ्कुमसमश्रुभिर्नः बहतु मधुपति तन्माननीनां प्रसादम् यदु सदसि विडम्ब्यं यस्य दूतस्त्वमीदृक्। मृगयोरेव कपीन्द्रं बिभ्यते लुब्धधर्म स्त्रियमकृतविरूपां स्त्रीजितः कामयानां बलिमपि बलिमत्वा वेष्टयध्वांशवदयस् तदनमसितशक्यैर्दुस्त्यजस्तत्कथार्थः। अहो यूयस्म पूर्णार्था भवत्यो लोकपूजिताः वासुदेवे भगवती यासामित्यर्पितं मनः। आसामहो चरणरेणुजसामहं स्याम् वृन्दावने किमपि गुल्मलतौषधीनाम्। या दुस्त्यजं स्वजनमार्यपथं च हेत्वा भेजुर्मुकुन्द पदवीं श्रुतभेजमज्ञाम्। वन्दे नन्दव्रजस्त्रीणां पादरेणुमभीक्ष्णस यासां हरिकथोद्गीतं पुनाति भुवनत्रयम्। इन श्रुत्वा गुणान् भुवन सुन्दर शृण्वतां ते निर्विश्य कर्णविवरैः हरतोऽङ्गतापम्। रूपं दृशां दृश्यमतामखिलासलाभम् त्वय्यच्युता विशति चित्रमपत्रपं मे। अंतःपुरान्तरचरी मनिहत्य बन्धु वामुदवहे कथमिति प्रमदाम्यपायम्। पूर्वेद्युरस्तमहती कुलदेवी यात्रा यस्यां बहिर्नववधू गिरिजामुपेयात् गिरिजामुपेयात्। दुर्भगाया न मे धाता नानुकूलो महेश्वरः देवी वा विमुखा गौरी रुद्राणी गिरिजा सती। नमस्ते त्वाम्बिके भीक्षणम् स्वसन्तानयुतां शिवाम् भूयात्पतिर्मे भगवान् कृष्णस्तदनुमोदताम्। शौरैः सप्तदशाहं वै संयुगानि पराजितः त्रयोविंशतिभिः एकमहं परम्। योगेश्वरा प्रमेयात्मन् देवदेव जगत्पते हन्तुं नार्हसि कल्याण भ्रातरं मे महाभुज। कामस्तु वासुदेवान्तो दगदा प्राग्रुद्रमन्युना देहोपपत्तये भूयस् तमेव प्रत्यपद्यत। भवान् नारायण सुतः संवरेणाहतो गृहात् अहं तेऽधिकृता पत्नी रतिः कामो भवान् प्रभो। अहं देवस्य सवितुः दुहिता पतिमिच्छति
विष्णुं वरेण्यं वरदं तपः परममास्थिता तपः परममास्थिता अयं हि परमो लाभो गृहेषु गृहमेधिनां यन्नमैर्नीयते याम प्रियया धीरुभामिनी नगो नाम नरेन्द्रोऽहम् इक्ष्वाकुतनय प्रभो दानेष्वाख्यायमानेषु यदते कर्णवस्पृशम् पयस्वनी तरुणी शीलरूप गुणोपपन्नाः कपिला हेमशृङ्गी न्यायार्जितारूप्यखुरा सवत्सा दुकूलमालाभरणा ददावहम् राम राम महाबाहो न जाने तव विक्रमम् यस्यैकांसेन विधृता जगती जगतपते राम रामाखिलाधार प्रभावं न विदामते मूढानां नः कुबुद्धीनां चन्तुमर्हस्यते क्रमम् ननु ब्रह्मन् भगवतः सखा साक्षात् श्रियः पतिः ब्रह्मण्यस्य शरण्यस्य भगवान् सात्वतर्षभः और याचित्वा चतुरो मुष्टीन् विप्रान् पृथुगतण्डुलान् चैलखण्डेन तान् बद्ध्वा वर्त्रे प्रादादुपायनम् किम अनेन कृतं पुण्यम् अवधूतेन भिक्षुणा श्रियाहीनेन लोकेऽस्मिन् गर्हितेनादमेन च निरपेक्षं मुनिं शान्तं निर्वैरं समदर्शनम् अनुव्रजाम्यहं नित्यम् ऊये येत्यङ्घ्रिरेणुभिः अपि ब्रह्मन् गुरुकुलात् भवता लब्धदक्षिणात् समावृत्तेन धर्मज्ञः भार्योढा सदृशीनव वयं भ्रशं तत्र महानिलामुभिर्निहन्यमाना मुहुरम्बुसम्प्लवे दिशो विदन्तोऽथ परस्परं वने गृहीतहस्ता परबभ्रिमातुरा और इति मुष्टिं सकृज्जग्ध्वा द्वितीयां जगदुमाददे तावत् श्रीर्जग्रहे हस्तं तत्परा परमेष्ठिनः क्वाहं दरिद्र पापीयान् क्व कृष्णः श्रीनिकेतन ब्रह्मबन्धुरिति स्माहम् बाहुभ्यां परिरम्भितः अधनोऽयं धनं प्राप्य माद्यनुस्मैर्न मां स्मरेत् इति कारुणिको नूनं धनं मे भूरिना ददात् पत्नीं वीक्ष विस्फुरन्ती देवीं वैमानकीमिव दासीनां निष्ककण्ठीनां मध्ये भान्तिं सविस्मित जय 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 जामजित दोषग्रभीत गुणां त्वमसि यदात्मना समवरोद्ध समस्त भग अग जगदोकसामखिल सत्यवबोधकते
क्वचिदजयात्मना चरतोऽनुचरे निगमः। ये वेदस्तुति। अतीव कौमलौ तात चरणौ ते महामुने इत्युक्ता विप्रचरणौ मर्दयन् स्वेन पाणिना। मन्ये कुतश्चित् भयमच्युतस्य पादाम्बुजोपासनमत्र नित्यम्। उद्विग्नबुद्धेरसदात्मभावात् विश्वात्मना यत्र निवर्तते भीः। पृथिवी वायुराकाश आपोऽग्निश्चन्द्रमा रविः तपोतो जगरः सिन्धु पतंगो मधुप्रदगजः। मधुहा हरिणो मीनः पिङ्गलः पुररोर्भकः। कुमारी सरकृत सर्प ऊर्णनाभिः सकृत। अग्निमाद्यो शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। आरार्तिक्यं समर्पयामि श्रीपुराणपुरुषोत्तमाय नमः। जलेन शीतलीकरणं मन्त्रपुष्पाञ्जलिं। हरिः ओम्। जैनेन जन्मयजन्त देवास्तानि धर्माणि प्रथमान्य तेहनाकं महिमानः सचन्त चन्द्रपूर्वे साध्याः सन्ति देवाः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ महालक्ष्मै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। सेवन्ति गावकुलचम्पकपाटलाब्ध्यै पुण्णागजातकरवीरलशालपुष्पै बिल्वप्रवालतुलसीदलमञ्जरीः स्वाम्बोजयामि जगदीश्वर मे प्रसीद। नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त्वा गृहाण परमेश्वरः। मन्त्रपुष्पाञ्जलिं समर्पयामि।